ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावहां ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामस्वं पुरुषाणहम् अस्य पूर्वामृतमध्याम् अस्तिनाथप्रबोधिनीं श्रियं देवीमवह्वये श्रीर्मा देवीर्जुषताम् कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामियोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेण शतां त्वां वृणीं आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैतुमान् देवसखकीर्तिश्च मनिनाशः प्रादुर्भूतोऽस्मि राष्ट्रे यस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्नुद मे गृहातु गन्धद्वारान्तुरादर्शा नित्यपुष्टाङ्करीषिणीं ईश्वरीगुं सर्वभूतानां तामियोपह्वये श्रियं मनसः कममाकूतिं वाचः सत्यमसीमहीं पशूनागुम्ब्रह्मण्यस्य मयि श्रीश्रीतामिषः कर्दमेन प्रजाभूता मयि सम्भवकर्धमां स्वयं वाचज मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लीतवसमे गृहे निज देवीं मातरं श्रियं वासज मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यःकरिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषाणहम् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयातु श्रीर्वच्चश्वमायुष्यमारोग्यमाविधात्वमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः ॐ शान्तिः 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 ॐ सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपातुं स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतयच्च भव्यं मुतामृतत्वस्येषाणः यदन्नेनातिरोहति एतावानस्य महिमाम् अतो जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वपदयत्पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं चक्रामतो शासनानशने अभि तस्माद्धिराडजायतां विराजो अधिपूरुषः स जातो अत्यरिच्छतां पश्चाद्भूमिमधोपुरः यत्पुरुषेण हविषा देवायज्ञमतन्वतां वसन्तो अस्यासीदाज्यं ग्रीष्मयध्वस्य रद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधकृताः देवायज्ञं तन्वाणाः अवध्नन् पुरुषं पशुं तैयज्ञं वरेषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा यजन्तां साध्या रसयश्च ये तस्मादिज्ञाः सर्वहुतः संवृतं वृषदाज्यं पशुगुस्तागुश्चक्रे वायुव्यानो आरण्यान् ग्राम्याश्च ये तस्मादिज्ञाः सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागुं च जज्ञिरे तस्मात् यजुस्तस्मादजायतां तस्मादस्वा अजायन्ताम् एके चोभया ततः गावो हजज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कथिताभ्यकल्पयन् मुखं किमस्य कौ बाहु कामो रूपाधा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य द्वैस्यः पद्यागुं शूद्रो अजायतां चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायतां मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायतां नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्ततां पद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन् यदास्ते
धाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् प्रदिशस्तसस्रः तमेवं यद्वानमृति भवति नान्यः पन्थ अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानस्य सन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्य सम्भूतपृथिव्यैरसाच्च विश्वकर्मणः संवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमायाणमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतः भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्यात्तम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणाम् तच्चैयोरावृणीमहे गातुयज्ञाय गातुयज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं चन्नो अस्त्वद्युपदे चञ्चतुष्पते ॐ शान्तिः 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 ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः परुषदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनी कर्मफलेषु जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मा स्वस्तिभिरति दुर्गाणि विश्वा पोश्च पृथिवी बहुला नवृर्वी भवातोकायतनया ह्यशय्योः विश्वानिनो दुर्गः जातवेदस्यन्दुन्ननावा दुरितातिवर्षीम् अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनां पृतनाजितगुं सहमानमुग्रमग्निगुं भुवेम परमासदस्तातु स नः परुषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमेढ्यो अध्वरेषु सनाच्च होता नव्यससस्सी स्वाञ्च आग्ने तनुवं पिप्रयस्व स्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयजो निषक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमपि संवसानो वैष्णवीन् लोकैहमादयन्तां कात्यायना विद्महे कन्यकुमारि धीमहि तन्नो दुर्गिः प्रचोदयातु ॐ शान्तिः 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 ॐ पृथिवी शान्ता सागिणा शान्ता सा मे शान्ता शुचिगुं शमयतु अन्तरिक्षगुं शान्तं तद्वाहिना शान्तं तन्मे शान्तगुं शुचिगुं शमयतु द्यौः शान्ता सादित्येन शान्ता सा मे शान्ता शुचिगुं शमयतु पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्द्यौः शान्तिर्दिशः शान्तिरवान्तर्दिशाः शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिं चन्द्रमाः शान्तिर्नक्षत्राणि शान्तिरापः शान्तिर्रोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिर्याः शान्तिरश्वः शान्तिं पुरुषः शान्तिर्ब्रह्मः शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः तयाहगुं शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः येह श्रेश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तमनोत्तिष्ठन्तु मामाग्श्रेश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाशिषुः आबिर्गेर्भिर्यदतो नवो नमाप्याय हरिवो वर्धमानः यदा स्तोतृभ्यो महिगोत्रारुजासि भूयिष्ठभाजो अदते श्यामां ब्रह्मप्रावादि स्म तन्नो माहासीतु ॐ शान्तिः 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 ॐ सन्त्वा सिञ्चामि यजुषा प्रजामायुर्दनं च ॐ शान्तिः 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 ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः शान्तिः शान्तिः
ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः शान्तिः शान्तिः